नमस्कार मित्राणि शुभसन्ध्या। संस्कृतव्याकरणसम्पर्के ये केऽपि अध्ययनं कर्तुम् इच्छन्ति पुनश्च ये केऽपि शिक्षाशास्त्रीनिमित्तमपि सिद्धतां कुर्वन्ति तेषां कृते एव सत्रमिदम् अत्यन्तं महत्त्वपूर्णं तु भवति एव। पुनश्च ये केऽपि संस्कृतव्याकरणसम्पर्के अपि चर्चासत्रे भागं ग्रहीतुम् इच्छन्ति तेषां कृते अपि महत्त्वपूर्णं भवति। अद्य वयं पश्यामः एव शिक्षाशास्त्री प्रवेशपरीक्षार्थं वयं यत् प्राक्टीस् सेट् द्वितीयम् आयोजितवन्तः तस्य प्रश्नपत्रस्य एव सम्प्रति मूल्याङ्कनं कुर्मः एव। तत्र व्याकरणसम्पर्कीय नाम 40 प्रश्नाः आसन्, यत्र केवलं शब्दरूपसम्पर्के पुनश्च सन्धिसम्पर्के प्रश्नाः आसन्। अद्य वयं तेषां प्रश्नानां विषये एव चर्चां कुर्मः एव। यदि भवन्तः एतावत् पर्यन्तं तत्र प्राक्टीस् सेट् मध्ये भागं न गृहीतवन्तः इदानीमपि तद् लिङ्क् डिस्क्रिप्षन् मध्ये अस्ति, तत्र गत्वा भवन्तः प्रारम्भिकसमये भागग्रहणं कुर्वन्तु, अनन्तरम् अत्र आगत्य समीचीन उत्तराणि एव पश्यन्तु एव। सम्प्रति प्रारम्भं कुर्मः। अद्य अस्माकं चर्चासत्रे ये केऽपि नाम शब्दरूपाः सन्ति ते मुख्यतः अकारान्त पुल्लिङ्गशब्दः, आकारान्त अपि शब्दाः सन्ति, हर्षैकारान्त दीर्घैकारान्त शब्दाः सन्ति, उकारान्त हर्षोकारान्त दीर्घोकारान्त अपि शब्दाः वर्तन्ते, ऋकारान्त शब्दः, एकारान्त शब्दः, ओकारान्त शब्दः, पुनश्च हलन्त नकारान्त यथा राजन् शब्दः एतादृशाः अपि शब्दाः अपि सन्ति एव। अद्य वयम् एतेषां शब्दानां विषये सामान्यरूपेण एव चर्चां कुर्मः एव। प्रारम्भिकसमये प्रश्नः अस्ति, छात्रशब्दस्य षष्ठी बहुवचने किं रूपं भवति? छात्रशब्दस्य षष्ठी बहुवचने किं रूपं भवति? चत्वारः विकल्पाः सन्ति, छात्राणां, छात्राणां, छात्राणाम, छात्राणाम। समीचीनम् उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति एव। चत्वारः विकल्पाः सन्ति एव। अत्यन्तः सरलः प्रश्नः एव अस्ति एव, अत्र संशयः नास्ति यत् छात्रशब्दस्य षष्ठी बहुवचने छात्राणाम् इति शब्दमेव शुद्धं भवति एव। छात्राणाम् इति न भवति, यतोहि णत्वविधि अनुगुणं ऋकारात् अथवा रकारात् परं यदि न वर्णः आगच्छेत् तत्र परिवर्तनं भवति णवर्णे, अतः छात्राणाम् इति शब्दमेव शुद्धं भवति। छात्रशब्दे षष्ठीविभक्ति किं भवति? छात्रस्य, छात्रयोः, छात्राणाम्, एतदेव शुद्धं भवति एव। परवर्ती प्रश्नं प्रति पश्यन्तु गच्छामः। द्वितीयप्रश्नः अस्ति, फलशब्दस्य प्रथमा बहुवचने किं रूपं शुद्धम्? अत्यन्तः सरलः प्रश्नः अस्ति। फलं शब्दः नपुंसकलिङ्गः वर्तते, अकारान्त नपुंसकलिङ्गः। फलशब्दस्य प्रथमा बहुवचने किं रूपं शुद्धं भवति? फलाः, फलानि, फलानि दीर्घैकारः अस्ति, फलनि। पश्यामः चेत् अत्र समुचितम् उत्तरं भवति एव, फलानि इति। अत्र समुचितम् उत्तरं भवति द्वितीयविकल्पः फलानि इति। यतोहि फलं शब्दः कथं प्रचलितं? फले फलानि, पुनश्च द्वितीयविभक्त्यामपि फलं फले फलानि। अतः अनन्तरम् अकारान्त पुल्लिङ्गवत् एव प्रचलति एव, अतः अत्र सम्यक् उत्तरं भवति फलानि इति। द्वितीयविकल्पः फलानि एव समीचीनमेव भवति। भवन्तः अत्र उत्तराणि लिखन्तु, पुनश्च अन्ते अपि तत्र सूचयन्तु भवन्तः कियत् अङ्कान् प्राप्नुवन्ति। तृतीयप्रश्नः अस्ति, वृक्षशब्दः। वृक्षशब्दः भवति अकारान्त पुल्लिङ्गशब्दः, यथा बालकशब्दः, यथा रामशब्दः, तथैव वृक्षशब्दः अस्ति एव। वृक्षशब्दस्य तृतीय एकवचने किं रूपं शुद्धं भवति? वृक्षेण, वृक्षण, वृक्षेण, वृक्षान्। तृतीय एकवचने इति पृच्छति एव। तृतीय एकवचने किं रूपं शुद्धं भवति? एकवारं वृक्षशब्दमेव स्मरन्तु। वृक्षः, वृक्षौ, वृक्षाः, वृक्षं, वृक्षौ, वृक्षान्, वृक्षेण, वृक्षाभ्यां, वृक्षैः। तर्हि तृतीय एकवचने किं रूपं भवति? वृक्षैः एतद् रूपमेव शुद्धं भवति। वृक्षेण बहुवचने वृक्षैः, एकवचने वृक्षेण इति रूपमेव शुद्धं भवति एव। सम्प्रति परवर्ती प्रश्नं प्रति गच्छामः। चतुर्थप्रश्नं पश्यामः। अत्यन्तः सरलाः प्रश्नाः सन्ति एव। शनैः शनैः आगच्छति एव। अकारान्त अनन्तरम् आकारान्त आगमिष्यति, पुनश्च हर्षै दीर्घै, अनन्तरम् उकारान्त ओकारान्त, एवं प्रकारेण आगमिष्यन्ति। प्रारम्भिकसमये सरलाः प्रश्नाः सन्ति एव। प्रश्नशब्दस्य द्वितीय बहुवचने किं रूपं शुद्धं भवति? प्रश्नः अस्ति, प्रश्नशब्दः। प्रश्नः भवति पुल्लिङ्गान्तशब्दः। प्रश्नः पुल्लिङ्गः, उत्तरं नपुंसकलिङ्गः भवति, अतः पुल्लिङ्गात् प्रश्नः अस्ति। पुल्लिङ्गप्रश्नशब्दस्य द्वितीय बहुवचने किं रूपं भवति? प्रश्नानि, प्रश्नानि, प्रश्ननि, प्रश्नान्। पश्यामः चेत् अत्र समुचित उत्तरं भवति प्रश्नान् इति। प्रश्नशब्दस्य द्वितीय बहुवचने प्रश्नान् इति भवति, यथा छात्रान् तथैव प्रश्नान्। प्रश्नः, प्रश्नौ, प्रश्नाः, प्रश्नं, प्रश्नौ, प्रश्नान्, अतः अत्र समुचितं विकल्पः भवति प्रश्नान् इति।
द्वितीया बहुवचने किं रूपं भवति प्रश्नान् इति रूपमेव शुद्धं भवति एव। सम्प्रति परवर्ती प्रश्नं प्रति गच्छामः। मित्रशब्दस्य षष्ठी द्विवचने किं रूपं शुद्धं? मित्रशब्दः, मित्र इत्युक्ते अत्र अर्थद्वयं भवति। एकं भवति मित्रम् इति, मित्रं नपुंसकलिङ्गं भवति, यस्य पर्यायवाची शब्दः भवति सखा इति। अन्यम् एकं मित्रशब्दः अस्ति पुल्लिङ्गे, पुल्लिङ्गे मित्रशब्दस्य अर्थं भवति सूर्यः। मित्रशब्दस्य अर्थद्वयं भवति। मित्रः इति अस्ति, विसर्गः अस्ति चेत् तत्र वक्तुं शक्नुमः सः सूर्यस्य पर्यायवाची शब्दः इति। किन्तु यदि हलन्तकारः अस्ति, मा हलन्तः अस्ति, तत्र किं भवति? नपुंसकलिङ्गे भवति। मित्रम् इत्युक्ते तत्र तस्य पर्यायवाची भवति सखा इति। मित्रशब्दस्य षष्ठी द्विवचने किं रूपं भवति? षष्ठीविभक्तिम् एकवारम् अवगच्छन्तु। यतोहि नपुंसकलिङ्गः भवतु अथवा पुल्लिङ्गः भवतु, उभयत्र किं भवति? समानरूपेण षष्ठीविभक्तिः भवति एव। अतः षष्ठीविभक्तिः एकवारं स्मरन्तु। मित्रस्य, मित्रयोः, मित्राणां। पश्यन्तु मित्राणाम् इति कुत्र, मित्रयोः इति कुत्रचित् अस्ति वा? मित्रोः, मित्रयोः दीर्घैकारः अस्ति। सी आप्शन् पश्यन्तु, मित्रयोः हर्षैकारः अस्ति, अनन्तरं मित्यु पश्यामः चेत् तत्र समुचितविकल्पः भवति मित्रयोः। तृतीयविकल्पः एव आप्शन् सी एव अत्र समुचितं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। षष्ठः प्रश्नः अस्ति, शिक्षाशब्दस्य तृतीये एकवचने किं रूपं सिद्धं भवति? इतः आरम्भः भवति आकारान्तशब्दानामेव। शिक्षा आकारान्तः भवति, आकारः अस्ति। शिक्षाशब्दस्य तृतीय एकवचने किं रूपं शुद्धमस्ति? शिक्षाशब्दस्य तृतीय एकवचने किं रूपं शुद्धमस्ति? केचन अपि नाम कन्फ्यूस् भवन्ति। यथा पश्यन्तु, अत्र ए अनन्तरं सी विकल्पः अस्ति, तत्रापि सी विकल्पमेव चेतव्यम्। अत्र सी अस्ति चेत् तत्र बी इति विकल्पं चयनं कुर्वन्ति चेत् अशुद्धं भवति एव। तत्रापि आप्शन् मध्ये नाम यदि प्राक्टिस् सेट् भवति तत्रापि सी आप्शन् एव चयनं कुर्वन्तु। शिक्षाशब्दस्य तृतीय एकवचने किं रूपं शुद्धं भवति? शिक्षणे, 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 शिक्षया, शिक्षया। प्रायः आप्शन् बी डी एव समान एव अस्ति एव, अत्र कापि परिवर्तनं नास्ति एव। शिक्षाशब्दः पश्यन्तु, आकारान्तशब्दः अस्ति, यथा लताशब्दः तथा शिक्षाशब्दः। शिक्षाशब्दस्य तृतीय एकवचने किं रूपं शुद्धं? पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति शिक्षया इति। यथा लतया, वालिकया, तथैव किं भवति? शिक्षया इति। अतः आप्शन् द्वयं बी अथवा डी उभय आप्शन् एव तत्र शुद्धं भवति एव। परवर्ती प्रश्नं प्रति गच्छन्तु। सप्तमः प्रश्नः अस्ति, क्षमा शब्दस्य सप्तमे एकवचने किं रूपं शुद्धं? क्षमाये, क्षमे, क्षमायाः अथवा क्षमायाम्। अत्रापि भवन्तः द्रष्टुम् अर्हन्ति आकारान्तशब्दः अस्ति एव क्षमाशब्दः। यथा लताशब्दः अस्ति तथैव क्षमाशब्दः अस्ति। पूर्वमपि दृष्टवन्तः, पूर्वप्रश्नमपि आसीत् शिक्षा इति। सर्वत्र आकारः एव अस्ति एव। क्षमा, शिक्षा एतेषु सर्वत्र एव किम् अस्ति? आकारः अस्ति एव। क्षमाये, क्षमे, क्षमायाः, क्षमायाम्। पश्यामः चेत् अत्र समुचीनं विकल्पं भवति क्षमायाम् इति। क्षमाशब्दस्य सप्तमी एकवचने किं रूपं शुद्धं भवति? क्षमायाम् इति रूपमेव शुद्धं भवति एव। लतायां, शिक्षायाम् एवं प्रकारेण आकारान्तः भवति चेत् तत्र क्षमायाम् एव रूपं शुद्धं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। ऋषि शब्दस्य षष्ठी एकवचने किं रूपं शुद्धम् अस्ति? ऋषेः, ऋषे, ऋषिस्य, ऋषः। किं पृच्छति अत्र? इतः पश्यन्तु, इकारान्तशब्दः आगच्छति, इकारान्तपुल्लिङ्गशब्दः। ऋषिशब्दस्य षष्ठी एकवचने किं रूपं शुद्धं? ये केपि जानन्ति ते वक्तुम् अर्हन्ति एव। ऋषिशब्दस्य षष्ठी एकवचने अत्र पश्यामः चेत् अत्र सम्यक् उत्तरं भवति ऋषेः इति। जानीमः एव, अत्र संशयः नास्ति एव, ऋषेः इति भवति। यतोहि ऋषिस्य इति न आगमिष्यति, यतोहि एतत् पुल्लिङ्गे एव सकारस्य आगमनं भवति, अतः अत्र सम्यक् उत्तरं भवति ऋषेः इति। परवर्ती प्रश्नं प्रति गच्छन्तु। नवमः प्रश्नः अस्ति। प्रश्नः अस्ति, हरिशब्दस्य सप्तमी द्विवचने किं रूपं शुद्धं? हरि अस्ति, इकारान्त शब्दः अस्ति एव, इकारान्तशब्दः, हरि इकारान्त पुल्लिङ्ग। चत्वारि विकल्पाः सन्ति, हरियोः, हरियोः, हरयोः, हर्ज्योः। समीचीनम् उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति एव। हरिशब्दस्य सप्तमी द्विवचने, एतत् प्रश्नः अस्ति, द्विवचने किं रूपं भवति? पश्यामः चेत् अत्र समुचितविकल्पः भवति हरिशब्दस्य सप्तमी द्विवचने हरियोः इति भवति एव। हरि पुनश्च तत्र यकार यः इति आगमनम् अस्ति, अत्र सामान्यरूपेण दर्शयामि। हरियुक्तयोः एतयोः आगमनं भवति। अत्र अनन्तरं किं भवति? हर इति भवति। अत्र हर पुनश्च योः, एतयोः मेलनं यदा भवति हर्योः इति रूपमेव शुद्धं भवति एव।
अतः समुचितविकल्पः अत्र भवति हर्योः इति सप्तमी द्विवचने। परवर्ती प्रश्नः अस्ति गिरिशब्दस्य सम्बोधन एकवचने किं रूपं शुद्धम्। गिरिशब्दः अस्ति एतदपि हर्षैकारान्त एव शब्दः भवति। गिरिशब्दस्य सम्बोधन एकवचने किं रूपं शुद्धं। गिरिः हे गिरि दीर्घैकारः अस्ति, हे गिरिः हर्षैकारः अस्ति विसर्गः अस्ति, पुनश्च हे गिरे। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। गिरिशब्दस्य सम्बोधन एकवचने किं रूपं शुद्धं भवति। पश्यामः चेत् अत्र सम्यक् उत्तरं भवति हे गिरे, हे गिरे इति एव अत्र शुद्धम् उत्तरं भवति एव। गिरिशब्द इकारान्तशब्दः अस्ति, इकारान्तशब्दस्य एव सम्बोधन एकवचने किं रूपं शुद्धम् इत्युक्ते अत्र हे गिरे इति रूपं शुद्धं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। एकादश प्रश्नः अस्ति पतिशब्दस्य पञ्चमी एकवचने किं रूपं शुद्धं। पत्यु पत्युः पत्यात् पत्याः। पञ्चमी एकवचने किं रूपं शुद्धम् इति पृच्छति एव। पश्यन्तु एव पतिशब्दस्य पञ्चमी एकवचने पश्यामः चेत् अत्र सम्यक् उत्तरं भवति पत्युः। पञ्चमी पुनश्च षष्ठी उभयत्र समान एव भवति, उभयत्र कापि समस्या नास्ति एव। पञ्चमी मध्ये यथा भवति पत्युः इति आगच्छति तथैव षष्ठी विभक्ति मध्ये अपि तथैव पत्युः इति रूपमेव भवति एव। अतः कुत्रापि संशयः नास्ति, पञ्चमी पृच्छतु अथवा षष्ठी पृच्छतु पत्युः इति लिखन्तु एव। परवर्ती तत्रापि ध्यानं दातव्यम्, उकार हर्षो भवति न तु दीर्घौ एव। परवर्ती प्रश्नः अस्ति मतिशब्दस्य तृतीय एकवचने किं रूपं शुद्धम्। मतिशब्दस्य तृतीय एकवचने किं रूपं शुद्धम् अस्ति। मत्याः मतीना मत्या मतीना। समुचितम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। मतिशब्दस्य तृतीय एकवचने किं रूपं शुद्धम् अस्ति। पश्यामः चेत् अत्र समुचितविकल्पः भवति मत्या इति। मत्या अत्र पश्यन्तु भवन्तः विसर्गः न आगच्छति। ऑप्शन ए मध्ये विसर्गः अस्ति किन्तु अत्र विसर्गः नास्ति, अतः सम्यक् उत्तरं भवति मत्या इति। मतिशब्दस्य तृतीय एकवचने किं रूपं शुद्धं मत्या इति रूपं शुद्धं भवति एव। सर्वेपि अत्र कमेण्ट् बाक्स् मध्ये अपि तदृशस्य उत्तराणि अपि लिखन्तु एव। अन्ते अपि सूचयन्तु भवन्तः कियत् अङ्कान् आनयन्ति अपि। एतेषां प्रश्नान् यदि भवन्तः प्राप्तुम् इच्छन्ति भवन्तः टेलिग्राम समूहे प्रवेष्टुम् अर्हन्ति। टेलिग्राम समूहस्य लिङ्क् यद् भवति तद् डिस्क्रिप्शन् मध्ये वर्तते एव। परवर्ती प्रश्नः अस्ति वारी शब्दस्य प्रथमा द्विवचने किं रूपं शुद्धं। वारी शब्दस्य प्रथमा द्विवचने किं रूपं शुद्धं भवति। पश्यन्तु अत्र वारिणी वारिणी दीर्घैकारः अस्ति, वारिणी उभयत्र दीर्घैकारः अस्ति, अत्र दीर्घै हर्षै अस्ति। अत्र एतादृशः प्रश्नः एव अधिकाधिक एव परीक्षासु आगच्छन्ति। SSET मध्ये इत्युक्ते शिक्षाशास्त्री प्रवेशपरीक्षा मध्ये एतादृशः प्रश्नः अधिकाधिक आगच्छन्ति एव। वारी शब्दस्य प्रथमद्विवचने किं रूपं शुद्धम् अस्ति। पश्यामः चेत् अत्र समीचीनविकल्पः भवति वारिणी इति। वारी शब्दस्य प्रथमद्विवचने वारिणी इति रूपमेव शुद्धं भवति एव। क्षम्यताम् अत्र वारिणी इत्युक्ते अत्र अहमपि तत्र विस्मृतवान्। अत्र वारिणी मध्ये किं भवति उभयत्र दीर्घैकारः एव अस्ति। अत्र सर्वदा वारी शब्दमध्ये यदा वयं लिखामः तत्र हर्षैकार दीर्घैकार विषये एव ध्यानं दातव्यं। वारिणी प्रथमद्विवचने पुनश्च द्वितीयद्विवचने किं भवति रकारे एव हर्षैकार आगच्छति, णकारे दीर्घैकार आगच्छति, वारिणी इति रूपं शुद्धं भवति एव। अतः अत्र किञ्चित् ध्यानं दातव्यं। यदा कदापि वयं वारी शब्दं लिखामः तदा सर्वदा ध्यानम् एतत् दातव्यमेव। अनन्तरं परवर्ती प्रश्नं प्रति गच्छामः। पुनश्च अस्ति वारी शब्दस्य पञ्चमी एकवचने किं रूपं शुद्धम् अस्ति। पुनश्च वारीतः एव प्रश्नः अस्ति वारी शब्दस्य पञ्चमी एकवचने किं रूपं शुद्धं भवति। अत्र पश्यामः चेत् अत्र समुचितविकल्पः भवति वारिणः इति। वारी शब्दस्य पञ्चमी एकवचने रूपं शुद्धं भवति वारिणः इति। तत्रापि हर्षैकार रकारे हर्षैकार एव आगच्छति न तु दीर्घैकार। विकल्प द्वितीयः शुद्धं भवति यतोहि अत्र दीर्घैकारः अस्ति। अत्र हर्षैकार अस्ति ऑप्शन सी मध्ये किन्तु अत्र विसर्गः नास्ति। पुनश्च डी ऑप्शन मध्ये वारीणाम् इति भवति तदपि अशुद्धं भवति। अतः सम्यक् उत्तरम् अत्र भवति वारिणः इति। तत्र रकारे अपि हर्षैकारस्य एव प्रयोगः भवति एव। वारी शब्दस्य पञ्चमी एकवचने वारिणः इति रूपमेव शुद्धं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। नदी शब्दस्य द्वितीया बहुवचने किं रूपं शुद्धम्। नदी शब्दस्य द्वितीया बहुवचने किं रूपं शुद्धं भवति। नदीन् नदीः नदी नदीः। चत्वारि विकल्पाः सन्ति एव। भवन्तः ये केपि शुद्धम् उत्तरं जानन्ति वक्तुम् अर्हन्ति एव। द्वितीय बहुवचने किं रूपं शुद्धं भवति नदी शब्दस्य।
पश्यामः चेत् नदीनीति न भवति, यथा बालकशब्दः अस्ति तथैव केचन चिन्तयन्ति, किन्तु तद् अशुद्धं भवति। नदीनीति अशुद्धं भवति। किं शुद्धम् अस्ति? नदीः, नदी, नदीः इति एव शुद्धरूपम् एव भवति एव। हर्षैकार विसर्ग न आगच्छति, केवलं दीर्घैकार अपि न आगच्छति, नदीः इति रूपमेव शुद्धं भवति। अनन्तरमस्ति देवी शब्दस्य षष्ठी एकवचने किं रूपं शुद्धं? देवी शब्दस्य षष्ठी एकवचने देवीस्य, देवीस्य एकस्मिन् स्थाने हर्षै अस्ति, अन्यस्मिन् स्थाने दीर्घैकार अस्ति। अनन्तरमस्ति देव्याः, देव्याः बि आप्शन् भवति देव्या, अनन्तरं डी आप्शन् भवति देव्याः इति विसर्ग आगच्छति। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति देवीस्य इति न भविष्यति, यतोहि स्यकारस्य आगमनं भवति पुल्लिङ्गे, पुल्लिङ्गे एव सकारस्य आगमनम् अस्ति, अतः ऑप्शन ए पुनश्च सी अशुद्धं भवति एव। अनन्तरं पश्यन्तु देव्या इति अस्ति, देव्या एतत् तृतीयविभक्त्यां भवति एव, न तु षष्ठीविभक्त्याम्, अतः सम्यक् उत्तरम् अत्र भवति देव्या इति विसर्गस्य आगमनं भवति एव। अत्र कस्य आगमनम् अस्ति? विसर्गस्य एव आगमनं भवति एव। शुद्धम् उत्तरं देव्या इति भवति। पञ्चमी मध्येपि समानरूपेण भवति एव। सम्प्रति परवर्ति प्रश्नं प्रति गच्छन्तु। गच्छन्ति शब्दस्य संबोधने एकवचने किं रूपं शुद्धं? गच्छन्ति शब्दस्य संबोधन एकवचने हे गच्छन्ति, हे गच्छन्ति, हे गच्छन्ति, हे गच्छन्ति समानरूपेण अस्ति, केवलं विसर्गस्य पुनश्च हर्षैकार दीर्घैकारस्य एव सामान्यपरिवर्तनम् एव अस्ति एव। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति। गच्छन्ति शब्दस्य अत्र संबोधन एकवचने रूपं भवति हे गच्छन्ति इति। गच्छन्ति शब्दस्य संबोधन एकवचने किं रूपं शुद्धं भवति? हे गच्छन्ति इति। यदा कदापि संस्कृते संबोधनं पृच्छति तत्र ध्यानं दातव्यं, यदि एतत् चिह्नम् अस्ति अथवा नास्ति। यदि एतत् चिह्नं नास्ति चेत् तत्र संबोधनम् इति न वक्तव्यम् एव, संबोधनचिह्नं भवेत् एव। द्वितीये हे इति पदस्य व्यवहारः भवति अथवा नास्ति। यदि हे इति पदस्य व्यवहारः न भवति तदपि अशुद्धं भवति, अतः एतत् चिह्नद्वयं ध्यानं दातव्यमेव। हे गच्छन्ति इति भवति रूपं शुद्धमेव। सम्प्रति परवर्ती प्रश्नं प्रति गच्छामः। कुमारी शब्दस्य सप्तमी एकवचने किं रूपं शुद्धं? शब्दः अस्ति कुमारी शब्दस्य सप्तम्ये एकवचने किं रूपं शुद्धम् अस्ति? कुमारे सप्तमी एकवचने इति पृच्छति एव। कुमार्ये, कुमार्यां, कुमार्यम चत्वारि विकल्पाः सन्ति। समीचीनं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। कुमारी शब्दस्य सप्तमी एकवचने किं रूपं शुद्धं भवति? पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति। कुमारी शब्दस्य सप्तमी एकवचने शुद्धं रूपं भवति कुमार्यां, यथा बालिकायां, यथा लतायां, तथैव नद्यां, तथैव कुमार्याम् एतत् दीर्घैकारान्तः अस्ति। कुमारी कुमार्यां, नदी नद्याम् एवं प्रकारेण परिवर्तितम् एव भवति एव। अतः कुमारी कुमार्यां, नदी नद्याम् एवं प्रकारेण परिवर्तनं भवति एव। सम्प्रति परवर्ती प्रश्नं प्रति गच्छामः। पृथ्वी शब्दस्य तृतीय एकवचने किं रूपं शुद्धं? पृथ्वी शब्दस्य तृतीय एकवचने किं रूपं शुद्धं भवति इति पृच्छति एव। पश्यामः चेत् अत्र चत्वारि विकल्पाः सन्ति। पृथिव्या, पृथिविना, पृथिव्या, पुनश्च पृथिविना। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। पश्यन्तु अत्र कथमस्ति। हर्षैकार दीर्घैकारस्य एव अधिकाधिक एव ध्यानं ददाति, तस्यैव तयोः एव परिवर्तनं भवति। पृथिव्या एकस्मिन् स्थाने हर्षैकारः अस्ति, अन्यस्मिन् स्थाने दीर्घैकारः अस्ति। पश्यामः चेत् अत्र सम्यक् उत्तरं भवति। पृथिवी शब्दस्य तृतीय एकवचने शुद्धं रूपं भवति पृथिव्या इति। एतस्य षष्ठी पञ्चमी रूपं कथं भवति? तत्र केवलं विसर्गस्य योजनं करोतु। पृथिवी अस्ति, पृथिव्या एतत् तृतीय विभक्त्यायां भवति। पञ्चमी षष्ठी मध्ये किं भवेत्? केवलं विसर्गस्य योजनं करोतु एव। पृथिवी पृथिव्याः एवं प्रकारेण लिखामः चेत् तदपि शुद्धं भवति एव। अतः तृतीय मध्ये पृथिवी पृथिव्या आगच्छति, पञ्चमी षष्ठी मध्ये विसर्गस्य आगमनं भवति एव। परवर्ती प्रश्नः अस्ति। गुरुशब्दस्य षष्ठी द्विवचने किं रूपं शुद्धम् अस्ति? गुरुशब्दस्य षष्ठी द्विवचने गुरुस्य, गुरोः, गुर्योः, गुरुवोः, गुरुवोः एवं प्रकारेण चत्वारि विकल्पाः सन्ति एव। पश्यामः चेत् अत्र किं समीचीनम् उत्तरं भवति? गुरुशब्दस्य षष्ठी द्विवचने किं रूपं शुद्धं भवति? गुर्वोः इति। द्वितीय षष्ठीविभक्त्याः द्विवचने किं रूपं शुद्धं भवति? गुरुवोः इति। गुरु अस्ति, क्षम्यताम् अत्र पुनश्च लिखामि किञ्चित्।
गुरु अस्ति पुनश्च उकारस्य स्थाने वकारस्य आगमनं भवति गुरुवौ इति भवति अनन्तरं ओकारस्य आगमनं भूत्वा एव गुरुवौ इति भवति रूपमेव। परवर्ती प्रश्नं प्रति गच्छामः। प्रभुशब्दस्य षष्ठी बहुवचने किं रूपं शुद्धम् अस्ति? प्रभुशब्दस्य षष्ठी बहुवचने किं रूपं शुद्धं भवति? प्रभूणां प्रभूणां प्रभूनां प्रभूनाम् एवं प्रकारेण चत्वारि विकल्पाः सन्ति एव। प्रभुशब्दस्य षष्ठी द्विवचने किं बहुवचने किं रूपं शुद्धं? पश्यामः चेत् अत्र समुचितं विकल्पं भवति। प्रायतः भवन्तः पश्यन्तु सर्वत्र हर्षोकार दीर्घोकार नकार णकारस्य एव प्रभेदमेव दर्शयति एव। प्रभुशब्दस्य षष्ठी बहुवचने रूपं भवति प्रभूणाम् इति। प्रभुशब्दस्य षष्ठी बहुवचने किं रूपं शुद्धं? प्रभूणाम् इति। परवर्ती प्रश्नं प्रति गच्छामः। तरुशब्दस्य द्वितीया बहुवचने किं रूपं शुद्धं? तरुशब्दस्य द्वितीया बहुवचने किं रूपं शुद्धं भवति? पश्यामः चेत् अत्र तथैव चत्वारि विकल्पाः सन्ति। तरुन् तरुण तरुन् तरुः। अत्रापि तत्र सम्यक् उत्तरं भवति। ये जानन्ति तेपि कामेण्ट् बाक्स् मध्ये लिखन्तु एव। तरुशब्दस्य द्वितीया बहुवचने रूपं भवति तरून् इति। तरुशब्दस्य द्वितीया बहुवचने शुद्धं रूपं तरून् इति एव भवति एव। तथैव परवर्ती प्रश्नः अस्ति। शत्रुशब्दस्य तृतीय एकवचने किं रूपं शुद्धं? शत्रुना शत्रुणा शत्रुणा शत्रुना। अत्रापि ये सम्यक् उत्तरं जानन्ति वक्तुम् अर्हन्ति एव। शत्रुशब्दस्य तृतीय एकवचने शुद्धं रूपं भवति शत्रुणा इति। शत्रु शत्रुणा इति रूपमेव शुद्धं भवति एव। परवर्ती प्रश्नः अस्ति। धेनुशब्दस्य प्रथमा द्विवचने किं रूपं शुद्धं? चतुर्विंशति प्रश्नः अस्ति। धेनुशब्दस्य प्रथमा द्विवचने किं रूपं शुद्धं? धेनुः धेनुः धेनु धेनु। चतुर्विंशति प्रश्नः अस्ति। धेनुशब्दस्य प्रथमा द्विवचने किं रूपं शुद्धं? धेनु उकार दीर्घो उकारान्त शब्दः अस्ति एव। धेनुशब्दस्य प्रथमा द्विवचने रूपम् अत्र शुद्धं भवति धेनु इति। ध्याने स्थापयन्तु। अत्र विसर्गस्य अपि आगमनं न भवति। धेनु धेनु धेनवः एवं प्रकारेण रूपं चलति एव। धेनु धेनु धेनवः तथैव भानु भानु भानवः प्रचलति। धेनु इति दीर्घोकारस्य एव आगमनं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। दारुशब्दस्य द्वितीया बहुवचने किं रूपं शुद्धं? दारुन् दारुः दारुणी दारुणी एवं प्रकारेण अत्र परिवर्तनं भवति एव। दारुशब्दस्य द्वितीया बहुवचने यदि पश्यामः चेत् दारु इति शब्दस्य अत्र दारु इति शब्दं श्रुत्वा भवन्तः भिन्नम् इति न चिन्तयन्तु। दारु अत्र काष्ठखण्डं भवति। दारु इत्युक्ते हिन्दीभाषया यद् मदिरां भवति तद् नास्ति। केचन दारु इति श्रुत्वा तदपि चिन्तयन्ति। दारु इति अर्थं भवति अत्र काष्ठखण्डम् इति भवति एव। अतः सम्यक् उत्तरं भवति दारुशब्दस्य द्वितीया बहुवचने शुद्धं रूपं भवति दारूणी इति। दीर्घैकारस्य आगमनं भवति एव। परवर्ती प्रश्नः अस्ति। वस्तुशब्दस्य पञ्चमी एकवचने किं रूपं शुद्धं? वस्तुशब्दस्य पञ्चमी एकवचने वस्तुन वस्तुनः वस्तात् वस्तुनः। अत्रापि तथैव उकारस्य एव प्रभेदं दर्शयति। वस्तुशब्दस्य पञ्चमी एकवचने शुद्धं रूपं भवति वस्तुनः इति। वस्तुशब्दस्य पञ्चमी एकवचने शुद्धं रूपं यदि पश्यामः चेत् तत्र शुद्धम् उत्तरं भवति वस्तुनः इति। परवर्ती प्रश्नं प्रति गच्छामः। अम्बुशब्दस्य सप्तमी एकवचने किं रूपं शुद्धं भवति? अम्बुशब्दस्य सप्तमी एकवचने किं रूपं शुद्धम्? अम्बुनी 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 पुनश्च अम्बुनी एवं प्रकारेण पुनश्च अत्रापि तथैव हर्षो दीर्घो पुनश्च हर्षे दीर्घैकार मध्ये एव प्रभेदं दर्शयति। अतः एतेषु क्षेत्रेषु ध्यानं भवन्तः अपि प्रयच्छन्तु। अम्बुशब्दस्य सप्तमी एकवचने किं रूपं शुद्धम्? अत्रापि पश्यामः चेत् अम्बुशब्दस्य सप्तमी एकवचने शुद्धं रूपं भवति अम्बुनी इति। केषुचित् स्थानेषु वकार क्षम्यतां वकार पुनश्च वकार मध्ये अपि प्रभेदं दर्शयति। अत्र न दर्शितवान् सम्यक्तया। वकार पुनश्च वकार एतयोः मध्ये अपि कुत्रचित् कन्फ्यूस् स्थापयति। अतः एतत् ध्यानेन भवन्तः स्थापयन्तु। एतत् अम्बुनी एव शुद्धं भवति। अम्बूनी एतदेव शुद्धम् अस्ति। अम्बुशब्दस्य सप्तमी एकवचने अम्बूनी रूपमेव शुद्धं। परवर्ती प्रश्नं प्रति गच्छामः। श्मश्रुशब्दस्य प्रथमा बहुवचने किं रूपं शुद्धं? श्मश्रुशब्दस्य प्रथम एकवचने किं रूपं शुद्धं? श्मश्रुशब्दस्य प्रथम बहुवचने भवति श्मश्रुणी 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 एवं प्रकारेण चत्वारि विकल्पाः सन्ति एव। ये सम्यक् उत्तरं जानन्ति वक्तुम् अर्हन्ति एव। श्मश्रुशब्दस्य प्रथम बहुवचने अत्र किं रूपं शुद्धं भवति? श्मश्रुशब्दस्य प्रथम बहुवचने रूपं भवति श्मश्रुणी इति रूपमेव शुद्धं भवति एव।
तथैव परवर्ती पश्यामः। नवविंशति प्रश्नः अस्ति वधू शब्दस्य चतुर्थी एकवचने किं रूपं शुद्धम् अस्ति? वध्वी, वधुवे, वधवे, वध्यै। वधू शब्दस्य चतुर्थी एकवचने अत्र दीर्घोकारान्त शब्दतः एव प्रश्नः अस्ति एव। वधू शब्दस्य चतुर्थी एकवचने किं रूपं शुद्धम् अस्ति? उकार अस्ति अतः सम्यक् उत्तरम् अत्र भवति वध्व्यैः इति। वध्वैः धकारात् परं वकारस्य आगमनम् अस्ति, पुनश्च ऐकारस्य आगमनम् अस्ति एव। वधू शब्दस्य चतुर्थी एकवचने शुद्धं भवति वध्वैः इति। परवर्ती प्रश्नं प्रति गच्छामः। इतः ऋकारान्त शब्दानामेव आरम्भः भवति। ऋकारे अधिकाधिकः मातृशब्दः, माताशब्दः, पुनश्च मातृशब्दः, पितृशब्दतः प्रश्नाः आगच्छन्ति एव। अतः एतत् शब्दद्वयं किञ्चित् भवन्तः सम्यक् रूपेण पठन्तु इति चिन्तनम् अस्ति ममापि। अत्र प्रश्नः अस्ति पितृशब्दस्य षष्ठी एकवचने किं रूपं शुद्धं? पितुः, पितु, पितृस्य, पितु। सम्यक् उत्तरं विकल्पं यदि पश्यामः चेत् अत्र सम्यक् उत्तरं भवति पितृशब्दस्य षष्ठी एकवचने रूपं भवति पितुः इति। तथा पञ्चम विभक्त्याम् अपि समानरूपेण भवति पितुः इति। माता शब्दस्य अपि तथैव भवति मातुः इति आगच्छति, तत्रापि तथैव पञ्चम विभक्त्याम् अपि मातुः इति आगच्छति। उभयत्र समान एव अस्ति। पितृशब्दस्य षष्ठी एकवचने पितुः इति अस्ति, मातृशब्दस्य षष्ठी एकवचने रूपम् अपि भवति मातुः इति। अतः अत्र किञ्चित् अस्माकं ध्यानं सर्वदा दातव्यमेव। यथा माता अस्ति तथैव पिता शब्दः प्रचलति, सामान्य केषुचित् स्थानेषु परिवर्तनं भवति, अन्यथा सर्वत्र समान एव चलति एव। अनन्तरं भवन्तः द्रष्टुमर्हन्ति मातृशब्दः आगच्छति एव। मातृशब्दस्य द्वितीया बहुवचने किं रूपं शुद्धम् अस्ति? मातृ, मातृः, मातृन्, मातृन् इति अस्ति एव। चत्वारः विकल्पाः सन्ति एव। केषुचित् स्थानेषु ऋकारस्य अपि नाम मातृशब्दे ऋकारस्य द्वित्वं भवति, इत्युक्ते द्विवारं प्रयोगः भवति। एतस्य प्रयोगः भवति एव। यथा भवन्तः अत्र द्रष्टुमर्हन्ति मातृ इति शब्दे अत्र प्रयोगः अस्ति ऋकारस्य एव। मातृशब्दस्य द्वितीय बहुवचने किं रूपं शुद्धम् अस्ति? मातृशब्दस्य द्वितीय बहुवचने यदि पश्यामः चेत् अत्र समुचितविकल्पः भवति मातृः इति। मातृशब्दस्य द्वितीय बहुवचने शुद्धं रूपं मातृः इति। इदानीं परवर्ती प्रश्नं प्रति गच्छामः। ऋकारान्तशब्दः आसीत् मात्राशब्दः, मातृशब्दः। बहुजनः अपि वदन्ति माताशब्दः इति। माताशब्दः नास्ति, माताशब्दः प्रथम विभक्त्यायां भवति एव। तत्र मुख्यशब्दः भवति मातृशब्दः इति। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नः अस्ति मातृशब्दस्य चतुर्थी एकवचने किं रूपं शुद्धं? मात्रे, मातृस्य, माते, मात्रे। अत्र पश्यामः चेत् अत्रापि तथैव शुद्धम् उत्तरं भवति। मातृशब्दस्य चतुर्थी एकवचने शुद्धं रूपं भवति मात्रे इति। मातृशब्दस्य चतुर्थी एकवचने शुद्धं रूपं भवति मात्रे इति। परवर्ती प्रश्नं प्रति गच्छामः। एतदासीत् मातृशब्दस्य चतुर्थी एकवचने किं रूपं शुद्धं? मात्रे इति रूपं शुद्धं भवति एव। गो शब्दस्य इतः ओकारान्तशब्दानामेव आरम्भः भवति। भवन्तः द्रष्टुमर्हन्ति ओकारान्तशब्दानामेव आरम्भः भवति। गो शब्दस्य द्वितीय बहुवचने किं रूपं शुद्धं? गो शब्दस्य द्वितीय बहुवचने किं रूपं शुद्धम् अस्ति इति प्रश्नं करोति एव। गावः, गान्, गाः, गोन्। एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव। अत्रापि पश्यामः चेत् अत्रापि सम्यक् विकल्पः भवति गाः इति। गो शब्दस्य द्वितीय बहुवचने शुद्धं रूपं भवति गाः इति। तथा परवर्ती प्रश्नः अस्ति गो शब्दस्य षष्ठी बहुवचने किं रूपं शुद्धं? गवं, गौणां, गोनां, गवाम्। अत्रापि सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। गो शब्दस्य षष्ठी बहुवचने शुद्धं रूपं भवति गवाम् इति। गो शब्दस्य षष्ठी बहुवचने शुद्धं रूपं गवाम् इति। अनन्तरम् अस्ति 35 प्रश्नः गुणीन् शब्दस्य षष्ठी बहुवचने किं रूपं शुद्धं? गुणीनां, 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 गुणीनाम्। एवं प्रकारेण चत्वारः विकल्पाः सन्ति। अत्रापि सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति। अत्रापि सम्यक् उत्तरं भवति गुणी शब्दस्य षष्ठी बहुवचने रूपं भवति गुणीनाम् इति। यथा बालकानां, बालिकानां तथैव गुणीनाम् इति शब्दमेव शुद्धं भवति एव। परवर्ती शब्दः रोगिन् शब्दस्य पंचमी एकवचने किं रूपं शुद्धं? रोगिन् शब्दस्य पंचमी एकवचने किं रूपं शुद्धम् अस्ति? रोगेः, रोगिणः, रोगीनां, रोगिणः। अत्र पश्यामः चेत् शुद्धम् उत्तरं भवति। पूर्वमपि एतादृशप्रश्नस्य अभ्यासमपि कृतवन्तः एव। रोगिन् शब्दस्य पंचमी एकवचने शुद्धं रूपं भवति रोगिणः इति। रोगिन् शब्दस्य पंचमी एकवचने शुद्धं रूपं भवति रोगिणः इति।
गुणिनः इति आसीत् पूर्वं खलु। परवर्ती प्रश्नः अस्ति राजन् शब्दस्य तृतीया बहुवचने किं रूपं शुद्धम् अस्ति? राजभिः राजाभिः राजभिः राज्ञै। अत्र शुद्धम् उत्तरं भवति राज्ञै इति। क्षम्यतां, राजन् शब्दस्य तृतीया बहुवचने शुद्धं भवति राजभिः इति। अत्र राज्ञै इति उक्तं मया, किन्तु राजभिः एव शुद्धम् उत्तरं भवति एव। अनन्तरं सन्धितः प्रश्नत्रयमस्ति, एतेषां विषये अपि चर्चां कुर्मः एव। ममानुमत्या, अत्र सन्धिविच्छेदं कुर्मः चेत् सन्धिविच्छेदं भवति मम जुक्त अनुमत्या इति। मम जुक्त अनुमत्या ममानुमत्या दीर्घसन्धि भवति। अकसवर्ण दीर्घ इति पाणिनीयसूत्रम् अपि भवति। परवर्ती प्रश्नः अस्ति हन्त्यलक्षणम्। एतस्य सन्धिविच्छेदं कुर्मः चेत् हन्तियुक्त अलक्षणं, हन्तियुक्त अलक्षणम् एव भवति हन्त्यलक्षणं। यणसन्धि भवति इको यणाचि, एतदेव हन्तियुक्त अलक्षणं हन्त्यलक्षणं शुद्धं भवति एव। परवर्ती प्रश्नं प्रति गच्छन्तु। महोल्लोभः इत्यस्य सन्धिविच्छेदं प्रदर्शय। महोल्लोभः इत्यस्य सन्धिविच्छेदं कुर्मः चेत् महान् लोभः एव भवति। महान् लोभः महोल्लभः एतदेव सम्यक् उत्तरं भवति। मित्राणि, एते एव अद्यतन केचन प्रश्नाः आसन्, येषां सम्पर्के अद्य चर्चां कृतवन्तः। पुनश्च अग्रिमसत्रे श्वः मिलामः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वन्दे संस्कृतं, वन्दे मातरम्। धन्यवादः मित्राणि।